अस्तु प्रार्थनाश्लोकैः आरभामहे। ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अस्तु, सर्वेषां स्वागतम् अस्मिन् वर्गे। अद्य वयं प्रायः यतः बहवः जनाः न सन्ति, अद्य प्रायः वयं अभ्यासकक्षा इव किमपि कुर्मः। परन्तु प्रथमं गतकक्षायाः पाठः कः इति दृष्ट्वा वयम् अग्रे गच्छामः। अस्तु, अहं स्क्रीन् शेर् अपि करोमि। अस्तु, भवन्तः द्रष्टुं शक्नुवन्ति वा? शक्नोमि, परन्तु बहु लघु अस्ति वा? लघु अस्ति। इदानीं द्रष्टुं शक्नोति वा? सम्यक् सम्यक्, उत्तमम्। अद्य अस्तु, प्रथमं वयं सन्धिविषये नूतनान् पाठान् गतकक्षायां पठितवन्तः। अस्माकं प्रथमसन्धि व्यञ्जनसन्धिचतुष्टयम् आसीत्। जष्ट्वसन्धिः इत्युक्ते हार्ड् सन्धिः, तदनन्तरं चर्त्वसन्धिः अथवा क्षम्यतां, जष्ट्वसन्धिः साफ्ट् सन्धिः। आम्, अत्र आम्, अत्र मृदुव्यञ्जनमस्ति चेत्, परनिमित्तं मृदुव्यञ्जनमस्ति चेत् स्थानि इत्यस्मिन् स्थाने मृदुव्यञ्जनम् आगच्छति। जश् वर्णाः आदेशरूपेण, जश् नाम वर्गतृतीयाः, ज ब ग ड द इति, ते आदेशरूपेण आगच्छन्ति। चर्त्वं तस्य विपरीतदिश्यां हार्ड् सन्धि इति उच्यते। हार्ड् सन्धि इत्यत्र परनिमित्तं तु हार्ड् कान्सनेण्ट् अस्ति चेत्, कर्कषव्यञ्जनम् अस्ति चेत्, तस्मात् पूर्वमपि स्थानेः हार्ड् कान्सनेण्ट् भवति इति चर्त्वसन्धिः, तद् वयं जानीमः। श्चुत्वष्टुत्वसन्धिः एवं एतदपि वयं जानीमः। अतः एतत् सन्धिचतुष्टयं वयं दृष्टवन्तः। अनन्तरं गतकक्षायां वयम् इतोपि सन्धिद्वयं दृष्टवन्तः, छत्वम् अपि च अनुस्वारसन्धिः इति। छत्वम् इत्यस्य उदाहरणमस्ति एकनिमिषम्। अस्तु, एकनिमिषम्, अत्र नास्ति, परन्तु अहं दर्शयामि। एकनिमिषम्। कोऽपि उदाहरणं स्मरति वा? छत्वसन्धेः उदाहरणं किम् इति? तत् शिवः तत् शिवः इति, तत् शिवः इति भवति। तद् कथम् इति वयं पश्यामः। एकनिमिषम्। अस्तु, इदानीं पुनः अहं वदामि, अत्र
प्रथमं वयं सन्धिचतुष्टयं दृष्टवन्तः इति उक्तवान्। जष्ट्वसन्धिः तदनन्तरं अस्तु चुत्वसन्धिः अन्ते चर्त्वसन्धिः क्रमेण प्रथमं जष्टसन्धिः करणीयः अनन्तरं श्चुत्वा अथवा श्टुत्वा अनन्तरं चर्त्वसन्धिः करणीयः अत्र एतद् वयम् एकम् उदाहरणमपि दृष्टवन्तः सत् चित् इति वयं दृष्टवन्तः उदाहरणं प्रथमम् अत्र जष्टसन्धेः तकारस्य स्थाने दकारः सद् चित् इति भवति जष्ट्वसन्धेः कारणात् अनन्तरं दकारस्य स्थाने जकारः उत्तमं सज् सज् चित् इति दृष्टवन्तः श्चुत्वसन्धेः कारणात् अत्र पश्यन्तु श्चु नाम तकार तवर्ग टु चवर्ग इति ट्रान्स्फर्मेशन् तवर्गस्य यत् अस्ति तत् क्रमशः चवर्गः भवति इति अतः दकारस्य जकारः भवति तदनन्तरम् अत्र चकारः तु हार्श् कान्सोनेण्ट् कर्कशव्यञ्जनम् अतः अन्ते तु किं भवति सच् चित् अत्र चर्त्वम् इति कारणात् अत्र जकारस्य स्थाने चकारः आदेशरूपेण आगच्छति यतः अत्र हार्श् कान्सोनेण्ट् अस्ति अतः तस्मात् पूर्वमपि हार्श् कान्सोनेण्ट् एव भवेत् अतः सच्चित् इति रूपम् इदानीं पुनः एकवारं पश्यामः मृदु अथवा साफ्ट् कान्सोनेण्ट् ते के मृदुव्यञ्जनं इति किं वर्गतृतीया वर्गचतुर्थ वर्गतृतीयः वर्गचतुर्थः अपि च वर्गपञ्चमः अत्र अत्र प्रत्याहारः अस्ति अश् इत्युक्ते व्यञ्जनः प्लस् स्वराः वर्गतृतीय चतुर्थ पञ्चम व्यञ्जनानि अपि च स्वराः अश् इति अच् प्लस् हश् इति इदानीं हश् नाम किम् इति एकवारं पश्यामः अत्र हश् हकारात् आरभ्य अत्र जबगडद इति अत्र हायवरल अपि च न्यमङ्गनन इति वर्गपञ्चमाः जबगडद वर्गचतुर्थाः जबगडद इति वर्गतृतीयाः ते सर्वे मृदुव्यञ्जनानि इति ज्ञाताः अत्र मृदुव्यञ्जनानि अतः यत्र कुत्रापि वयं किं जगत् गुरुः इति वयं वदामः चेत् अत्र गकारः परनिमित्तम् अस्ति गकारः तु मृदुव्यञ्जनम् अस्ति इट् इस् अ साफ्ट् कान्सोनेण्ट् अतः तकारस्य स्थाने तस्य दकारः तस्य क्रमशः मृदुव्यञ्जनम् आगच्छति आदेशरूपेण जगद् गुरुः इति आगच्छति आदेशरूपेण जश् इति वर्गतृतीयाः एव आदेशरूपेण आगच्छन्ति एतद् वयं जानीमः अनन्तरं तु अस्तु एतद् तथा एव वयं श्चुत्वा श्टुत्वा अपि च चर्त्वं दृष्टवन्तः परन्तु वयं एतदपि जानीमः यत् क्रमशः
प्रवर्तन्ते सन्धयः क्रमशः प्रवर्तन्ते so one by one in order we have to apply इदानीम् अहं स्तुत्वमेव करोमि इति वदामः चेत् सम्यक् नास्ति अथवा प्रथमम् अहं चर्त्वं कृत्वा स्तुत्वं करोमि एतत् सर्वं सम्यक् नास्ति एतेन क्रमेण एव गन्तव्यं पाणिनीयक्रमः एषः if we are following Panini krama then we have to go this order अतः प्रथमं प्रायः व्यञ्जन सन्धिषु प्रथमः सन्धिः अस्ति जश्व सन्धिः it is the precursor for a lot of सन्धिः एतद् अतः एव पुनः अहम् उक्तवान् इदानीं गतकक्षायां वयं छत्वसन्धिः इति एकं दृष्टवन्तः छत्वसन्धेः उदाहरणम् अत्र पश्यामः अत्र उदाहरणम् अस्ति तत् शिवः इति यत् भाग्य महोदय उक्तवती मृदुव्यञ्जनम् एतद् वयं जानीमः अपि च कर्कशव्यञ्जनम् अथवा खरव्यञ्जनम् अथवा किं कठोरव्यञ्जनानि ते सन्ति खर् इति अत्रैव खरव्यञ्जनानि इति ज्ञायते खर् नाम अत्र वयं ज्ञातुं शक्नुमः खकारात् आरभ्य अत्र खप चटत चटत कपै शशस अतः ककारात् आरभ्य सकारपर्यन्तम् एते सर्वे हार्श कान्सोनेंट्स् सन्ति कठोरव्यञ्जनानि हार्श अतः चर्त्वम् इति हार्श अथवा हार्ड सन्धिः अस्ति जष्ट्व सॉफ्ट सन्धिः अस्ति एतदपि वयं जानीमः अस्तु इदानीं छत्वसन्धेः उदाहरणम् आसीत् क्षम्यताम् छत्वसन्धेः उदाहरणम् आसीत् तत् शिवः अस्तु वयम् एतत् तद् शिवः अस्तु अत्र अस्तु वस्तुतः even though sha is a harsh consonant tatapi according to Paniniya krama the jastva always applies if only jastva applies then it will stop here parantu anya sandeha api pravartante chet itopi किं परिवर्तनं भवति इत्युक्ते if this is actually a soft consonant then jastva sandhi will be the only one that applies but if it is not a soft consonant then there may be other sandhis apart from jastva that may apply अतः वयं क्रमशः गच्छामः अत्र तद् शिवः इति प्रथमं सर्वत्र प्रथमं जष्ट्वं प्रवर्तते अतः तद् शिवः इति आगच्छति तदनन्तरं पुनः किं स्तुत्वसन्धेः कारणात् तज् शिवः तदनन्तरं किं चर्त्वस्य कारणात् तत् शिवः इति अत्र शकारः तु हार्श कान्सोनेंट कर्कशव्यञ्जनम् अस्ति अतः चर्त्वसन्धिः अपि प्रवर्तते एतद् वयं जानीमः तत् शिवः इति सम्यक् रूपमेव तत् शिवः इति एकं रूपम् अस्ति परन्तु विकल्पेन छत्वसन्धिः प्रवर्तते इति वयं दृष्टवन्तः छत्वसन्धिः नाम शकारस्य स्थाने चकारः आगच्छति आदेशरूपेण आगच्छति त शिवः एवं छत्वसन्धिः विकल्पेन वयं दृष्टवन्तः विकल्पसन्धिः नाम किं नित्यसन्धिः नाम किम् इति संहिता नास्ति चेत् सन्धिः न करणीयः नास्ति यू डोंट नीड टू अप्लाई एनी सन्धि परन्तु
संहिता अस्ति चेत् नित्यसन्धिः चेत् करणीया एव we have to apply संहिता विकल्पसन्धिः चेत् तत्रापि विकल्पः अस्ति so we can choose to or not do अतः तच्छिवः अपि च तच्छिवः रूपद्वयमपि सम्यक् एव यतः छत्वसन्धिः विकल्पसन्धिः अस्ति एतद् वयं ज्ञातवन्तः इदानीम् एकवारम् अत्रापि पश्यामः छत्वसन्धिः when shakara is preceded by the first letter of a varga and is followed by vowel or yava astu atra ekनिमिषम् अत्र उदाहरणानि पश्यन्तु वाक् प्लस् शस्त्रम् अत्र शकारस्य स्थाने चकारः आदेशरूपेण आगच्छति कदा इत्युक्ते अत्र पूर्वनिमित्तम् अपि अस्ति परनिमित्तम् अपि अस्ति पूर्वनिमित्तं किं नाम वर्गप्रथमः ककारः चकारः टकारः पकारः वर्गप्रथमः पूर्व निमित्तम् अस्ति अनन्तरं परनिमित्तम् अस्ति अट् इति वस्तुतः अम् इति परन्तु अट् इति अत्र अट् नाम सर्वे स्वराः प्लस् हट् ह य वर अस्तु क्षम्यतां यार लव अस्तु हकारः अपि अस्ति परन्तु वी डोंट सी हकार यार लव एतत् अतः अत्र स्वरः शिवः इत्यत्र परनिमित्तम् अस्ति इकारः अतः तत् शिवः तत् शिवः अथवा तत् शिवः द्वयमपि सम्यक् यतः अत्र विकल्पसन्धिः तत् प्लस् श्मश्रु अस्तु तत् श्मश्रु इति मधुलिच्यते मधुलि मधुलिड् मधुलिट् छेते इति भवति अथवा शेते इत्यपि भवति त्रिष्टुप् शक्वर्यौ अस्तु एतत् किम् इति न जाने परन्तु अत्र शकारस्य स्थाने पुनः चकारः आदेशरूपेण आगच्छति एतदेव छत्वसन्धिः परन्तु वयं यथा ज्ञातवन्तः it usually does not apply in one step you have to go through multiple steps and in the end if you get अत्र वर्गप्रथमः स्थानी रूपेण आगच्छन्ति चेत् तत्र छत्वसन्धिः विकल्पेन प्रवर्तते एतत् जानन्तु एतद् वयं ज्ञातवन्तः तदनन्तरम् इतोपि एकः सन्धिः दृष्टः अनुस्वारसन्धिः इति एतद् वयं लेखननियमः इति प्रायः पठितवन्तः स्याम अत्र अहम् आगच्छामि इति भवति परन्तु अहं गच्छामि इति अत्र मकारस्य स्थाने अनुस्वारः आगच्छति तत्र बिन्दुः डाट् अनुस्वारः वस्तुतः there is a difference in pronunciation between makara and anuswara iti vayam drishtavantah अत्र मकारः तु मकार कथं वयं वदामः इति वयं जानीमः परन्तु अनुस्वारः यद्यपि सदृशं श्रूयते even though it sounds very similar it is not the same as makara अत्र बहवः जनाः बहुधा वदन्ति some people say you have to pronounce with the nose अतः अहं गच्छामि इति वक्तव्यम् इति केचन वदन्ति the anuswara has to be told with the not the lips closed but with the dantas closed अत्र अस्माकं dantaः sprashtavyaha the both the teeth above and below should press against each other
तर्हि कथं यत् वदामः तदेव अनुस्वारः इति केचन वदन्ति परन्तु प्रायः गुरुमुखात् ज्ञायते इदानीम् अस्माकं परम्परया पाठशालायां पठामः तत्र गुरुः यथा वदति तथा एव शिष्याः वदन्ति तथा जनाः वदन्ति अनुस्वारस्य उच्चारणं गुरुमुखात् एव ज्ञायते इति केचन जनाः वदन्ति अतः अहं गच्छामि इति अस्ति एवं एतदेव अनुस्वारसन्धिः वयं पूर्वं जानीमः एव अत्र परनिमित्तं स्वरः अस्ति चेत् परिवर्तनं नास्ति परन्तु परनिमित्तं व्यञ्जनम् अस्ति चेत् मकारस्य स्थाने अनुस्वारः आगच्छति इति नियमः एतद् सुलभं स्पष्टम् इति चिन्तयामि अतः वयम् अग्रे गच्छामः महोदय एकः प्रश्नः on the pronunciation so aham agachami the teeth have to touch as well not just the lips right? न तत्र ओष्ठ मकारस्य ओष्ठ तत्र उपु पद्मानीयानाम् ओष्ठौ इति अस्ति द उच्चारणस्थानं फार् पवर्गा इस् ओष्ठौ अपि च नासिका किं नासिका अनुस्वारस्य अनुस्वारः नाम बिन्दुः अत्र यत् लिखितं सो परन्तु मकार इस् जस्ट् द ओष्ठौ ओष्ठौ कथं वदामः lips only with the lips touching then right आम् ओष्ठौ पिदधातव्यौ पिहितव्यौ we have to close both the lips तदा मकारः आगच्छति परन्तु अनुस्वारः तु जनाः भिन्नभिन्नरूपेण वदन्ति नासिका अनुस्वारस्य इति एकं वार्तिकम् अस्ति so you have to involve the nasika in the pronunciation of anuswara अपि च दन्ताः स्पृष्टव्याः तदपि एकम् अस्ति so there are different views on how to exactly pronounce the anuswara what about with aham vahami तत्रापि यदि मकारः एव अस्ति तर्हि अहं वहामि इति मकारः नास्ति खलु महोदय अनुस्वारः अस्ति अहं वहामि अनुस्वारः अस्ति अस्तु अत्र संहिता नास्ति चेत् एवं भवेत् संहिता अस्ति चेत् एवं so it is an option you can either tell this or this परन्तु एवं वदामः चेत् अहं वहामि इति किमपि भवति अहं वहामि तत्र नासिकायाः स्वरः नासिकातः स्वरः आगच्छति किमपि प्रायः अत्र उत्तरभारतीय उच्चारणं पश्यामः चेत् दक्षिणभारतीय उच्चारणं पश्यामः चेत् तत्र भेदः अस्ति अनुस्वारस्य भेदः अस्ति इदानीं संस्कृतम् इति यत् वदामः अत्र दक्षिणभारतीयजनाः संस्कृतम् इति वदन्ति अनुस्वारस्य मकारः इव एव श्रूयते परन्तु यदि वयम् उत्तरभारते गच्छामः तत्र संस्कृतम् इति ते वदन्ति तत्र तु इतोपि नासिकातः शब्दः आगच्छति इति चिन्तयामि so there's a difference in the way they pronounce the anuswara भारतीय केषुचन स्थलेषु किञ्चित् मकारः इव श्रूयते अन्यत्र केषुचन स्थलेषु तत्र नासिकातः शब्दः बहु आगच्छति इति भाति so it is not a universal pronunciation तत्र भेदाः अपि सन्ति तत्र अस्तु एतद् वयं ज्ञातवन्तः इदानीं
इतोपि अस्तु किम् अस्तु इतोपि एकं विकल्पसन्धिं पठामः विकल्पसन्धिं पठामः अनुनासिकसन्धिः इति अनुनासिकसन्धिः तु अनुस्वारसन्धिः इव परन्तु अत्र अनुनासिकः नाम किम् पञ्चम वर्गपञ्चमी वर्गपञ्चमाः अनुनासिकाः इति उच्यन्ते अस्तु अनुनासिकाः वर्गपञ्चमाः अतः अत्र आदेशः कः अस्मिन् सन्धौ अस्तु वयं सन्धिः कः इति न दृष्टवन्तः परन्तु सन्धेः नाम्ना वयं ज्ञातुं शक्नुमः आदेशः कः इति आदेशः वर्गपञ्चमाः अथवा अनुनासिकाः प्रायः वयम् अनुस्वार अस्तु किम् अस्ति अत्र अहम् अस्तु अस्तु अत्र उदाहरणम् एवं भवति किम् अस्ति एकनिमिषं क्षम्यताम् इदानीं ज्ञायते अनुनासिकसन्धिः जगत् नाथः इति अत्र सकारस्य स्थाने नकारः प्रथमं यथा पूर्वं प्रथमं जष्ट्वं जगद् नाथः एतत् सर्वदा करणीयः जगद् नाथः जष्ट्व सन्धेः कारणात् तदनन्तरं अत्र अनुनासिकसन्धिः प्रवर्तते एवं वा जगत् नाथः एकनिमिषं कथं भवति अस्तु अनुनासिकसन्धिः अत्र वर्गतृतीयाः एव पदान्ते वर्गीयव्यञ्जनानि अनुनासिकः पदान्ते वर्गीयव्यञ्जनानि पदान्ते वर्गीयव्यञ्जनानि when a vargiya vyanjana is followed by an anunasika letter anunasika of the corresponding varga will be the adesha optionally astu astu अत्र पश्यन्तु वर्गीय व्यञ्जनानि आदेशरूपेण आगच्छन्ति क्षम्यतां वर्गपञ्चमाः आदेशरूपेण आगच्छन्ति स्थानी किं नाम अत्र वर्गतृतीयाः दृश्यन्ते परन्तु अत्र सूत्रमस्ति वर्गीयव्यञ्जनमेव अत्र सूत्रम् अहं दर्शयामि एकनिमिषम्
यरो अनुनासिके क्षम्यता आम् आम् सत्यं सत्यं यरोनुनासिके अनुनासिको वा इति तदेव अत्र अहं दर्शितवान् अत्र पश्यन्तु यर् वर्णस्य इति उक्तं यर् नाम स्थानी यर् इति ते वदन्ति यर् नाम किम् इत्युक्ते यर् सर्वाणि वर्गीयव्यञ्जनानि एव हकारात् विहाय प्रायः हकारात् विहाय क्षम्यताम् अत्र पश्यन्तु यर् अत्र किम् इति पश्यन्तु हय वरत् अत्र यकारात् आरभ्य अत्र सकारपर्यन्तं ह विहाय सर्वाणि व्यञ्जनानि सन्ति यर् परनिमित्तम् अस्ति अनुनासिकः परनिमित्तम् अस्ति अनुनासिकः अनुनासिकसन्धिः तर्हि स्थानी इत्यस्मिन् स्थाने आदेशः वर्ग तस्य वर्गपञ्चमः अत्र अत्र वर्गपञ्चमः एव अत्र अस्ति जगन्नाथः इति भवति अत्र पश्यामः केचन उदाहरणानि दत्तानि तदनन्तरं स्पष्टं भवति इति चिन्तयामि अस्तु भाग्या महोदय भवती प्रथमं जश्वसन्धेः आवश्यकं नास्ति इति अहं मन्ये महोदय अस्तु द्वितीय उदाहरणं तत्र अस्ति भवान् सूत्रपाठे यरो तत्र द्वितीय पूगात् प्रथमवर्णः स्थाने अस्ति तत्र पूगात् अत्र किम् उच्यते तकारस्य स्थाने चकारः स्तोः श्चुनाश्चुः इत्यस्मिन् सन्धौ श्चुत्वम् अस्तु परन्तु अत्र किम् उच्यते सानि किमपि व्यञ्जनम् अस्ति तत्र पञ्चमवर्णः आदेशरूपेण भवति वा जश्वस्य आवश्यकम् अस्ति वा नास्ति वा अस्तु एकनिमिषं नास्ति वा एकनिमिषम् उत्तमः प्रश्नः अत्र एकनिमिषं वयं पश्यामः अत्र भवेत् अत्र अत्र पश्यन्तु वस्तुतः तद् अस्ति परन्तु अत्र किं वदामः वर्गं अन्तरं न भवति वर्गस्य अन्तरं न भवति किम् जस्त्वसन्धे वर्गस्य अन्तरं न भवति खलु सकार जस्त्वसन्धेः अवकाशः अत्र नास्ति इति भवती वदति वा यतः तत्र either way I think it's a shortcut because in both cases you still stay on the same varga सत्यं right सत्यम् आम् आम् समाने एव वर्गे भवति अत्र तदेव
उक्तमस्ति इदं सूत्रं वर्गीयव्यञ्जनानां विषये एव प्रवर्तते वर्गीयव्यञ्जनानां यर् इत्युक्ते हकारं विहाय सर्वाणि व्यञ्जनानि इति वयं दृष्टवन्तः तत्रापि पदान्ते जष्ट्वे कृते वर्गीयतृतीयस्य अनुनासिके परे वर्गपञ्चमादेश अस्य सूत्रस्य फलं so even though अस्तु जनाः कथञ्चित् अपि so this is the thing with the व्याकरण rule you can combine 2 or 3 rules into a single rule and do tatra chinta mastu as long as the final answer is correct it is fine parantu atra uchyate the first jashtvam is done jashtve krite varga tritiyasya anunasike pare varga panchama adeshah asya sutrasya phalam in effect this is what happens iti atra uchyate parantu yat bhavantah vadanti tadapi samyak eva if we I mean it is not that Paniniya grammar is the only way to go about things naturally atra jagat natah iti pashyamah chet atra takarasya sthane nakarah agacchati iti vayam vaktum shaknumah eva tatra chinta nasti tadapi samyak eva parantu Paniniya krame evam bhavati pratamam jashtam tadanantaram kim anunasika sandhihi iti अनुनासिक संधिः अस्तु अनुनासिक संधेः नियमः कः इत्युक्ते अत्र पर निमित्तम् अस्ति अनुनासिकः अत्र अनुनासिकवर्णः भवेत् परनिमित्तं तस्मात् पूर्वम् अत्र यर् इत्युक्ते सर्वाणि व्यञ्जनानि इति चिन्तयन्तु परन्तु वस्तुतः वर्गतृतीयाः इत्येव प्रायः आगच्छन्ति तेषां स्थाने क्रमशः तस्य वर्गपञ्चमः आदेशरूपेण आगच्छति परन्तु विकल्पेन पुनः विकल्पेन अतः एतद् मुरारिः इति सम्यक् we cannot say एतत् मुरारिः we have to say एतद् मुरारिः यदि संहिता अस्ति we can say एतद् मुरारिः अथवा एतन् मुरारिः इति जष्ट्वे कृते रूपं सम्यक् किं विकल्पसन्धिः अस्ति विकल्पसन्धिः अस्ति उत्तमं विकल्पसन्धिः अस्ति just like अनुस्वारसन्धिः अनुनासिकसन्धिः अपि विकल्पसन्धिः छत्वमपि विकल्पेन एव छत्वमपि वयं तच्छिवः तत्र तच्छिवः अथवा तच्छिवः द्वयमपि विकल्परूपेण आगच्छति अतः एवं अनुनासिकसन्धिः अपि विकल्पेन कथं ज्ञायते नाम सूत्रात् कथं ज्ञायते नाम अत्र वा इति उक्तम् अस्ति किल वा नाम ऑप्शनली विकल्पेन और इति ऑप्शन अस्ति अतः जगन्नाथः अपि जगन्नाथः सम्यक् वा जगन्नाथः तदर्थं वयं सूत्रस्य क्रमं पश्यामः एकनिमिषं जगत् जगन्माता जगत् माता एवमेव आगच्छति जगद् माता तथा जगत् नाथः तथा एव परन्तु जगद् नाथः इति तावत् न दृश्यते प्रायः वयं जगन्नाथः इत्येव शृणुमः अतः यद्यपि विकल्पसन्धिः अस्ति तथापि प्रायः जनाः कृत्वा एव सन्धिं कृत्वा एव वदन्ति इति अत्र इतोपि उदाहरणमस्ति अनुष्टुभ् प्लस् न इति अनुष्टुब् न अत्र जष्ट्वं तदनन्तरम् अनुष्टुं न अस्तु अत्र विकल्पेन क्रियते अनुष्टुब् न अथवा अनुष्टुं न इत्यपि क्रियते अस्तु अत्र अस्तु वयं जानीमः प्रत्यये भाषायां नित्यम् अस्तु तत्र संहिता नित्या भवति एकपदे संहिता नित्या विदिन् अ सिंगल वर्ड संहिता नित्या इति वयं जानीमः सो अत्र तद्
मात्र अत्र मात्र इति प्रत्ययः अस्ति सो दिस् इस् एक्चुअली अ सिंगल वर्ड अतः संहिता नित्या सन्धिः करणीयः एव तत्र विकल्पः नास्ति तद् मात्र इति तन्मात्र इत्येव वक्तव्यं चिद् मयं चिन्मयम् इत्येव वक्तव्यम् इति अस्तु अत्र किमपि विशेषः नास्ति संहिता नित्या इति चिन्तयन्तु येषु सन्दर्भेषु पुनः एकवारं वदतु महोदय अत्र विकल्पः नास्ति वा विकल्पः नास्ति यतः संहिता नित्या अत्र किं संहितैकपदे नित्या नित्या धातुपसर्गयोः नित्या समासे वाक्ये तु सा विवक्षाम् अपेक्षते इति कारिका अस्ति संहिता एकपदे नित्या विदिन् अ सिंगल वर्ड वी हैव टू डू संहिता अत्र यद्यपि सन्धिः विकल्पेन आगच्छति तथापि करणीयः एव इति दिस् अ स्पेशल केस संहिता नित्या अस्ति सो then you see whether the sandhi is nitya sandhi or vikalpa sandhi and then you apply it asmin sandarbhe anunasika sandhi vikalpitah eva tathapi atra karaniyah eva ekapade karaniyah eva iti asti it's an exception to that rule astu etat chinta mastu तन्मात्र चिन्मय इति रूपाणि सन्ति इति जानन्तु तावदेव चिन्ता नास्ति if you go very deep into this it will get very confusing अतः अस्तु एतावत् पर्यन्तं जानन्तु तदेव पर्याप्तम् अस्माकं स्तरे तावत् पर्याप्तम् अस्तु नरेश महोदय भवान् अस्तु भाग्या महोदय भवती प्रथमं पठति वा सेकेंड फ्रॉम द्वितीयात् ओके षण्मुखः शिवस्य पुत्रः षड्मुखः षण्मुखः उत्तमं षड्मुखः या षण्मुखः उत्तमं नरेश महोदय तृतीयं दिन्नागाः दिक् दिक् नागः तथा पंचम वर्गस्य पंचम दिङ् नागाः उत्तमं वर्ग पंचमः आदेशरूपेण आगच्छति आदेशः भवति उत्तमं धन्यवादः सूर्या महोदय चतुर्थं सर्पः त्वं योचनं करोति एकनिमिषम् एतत् किं मोचनं मोचनम् अस्तु त्वक् मोचनं shedding the skin त्वक् मोचनं मन्निवासः इति अतिनिकटे एव अस्ति इतः अतिनिकटे एव अस्ति मत् निवासः इतः अतिनिकटे एव अस्ति नकारस्थाने नकार उत्तमम् अत्र मत् निवासः महोदय अतिनिकटे इत्युक्ते पार्श्वे इति निकटं नाम पार्श्वम् इति समीपम् अति पार्श्वे अति समीपे एव अस्ति मत् निवासः नाम गृहम् इति चिन्तयन्तु मत् नाम मम गृहम् इतः समीपे अति समीपे एव अस्ति अस्तु शारदा महोदय अग्रिमं बृहन् नगरम् एतत् बृहत् नगरम् एतत् नकारस्य स्थाने तस्य पञ्चमवर्णः नकारः भवति आदेशः भवति बृहत् नगरम् उत्तमम् अस्तु अत्र एकम् अहं वक्तुं विस्मृतवान् अत्र मन्निवासः इति अस्ति किल
तत्र मत् निवासः इति अत्र किम् अस्ति एकपदे वा धातुपसर्गयोः वा समासे वा अथवा पदद्वयं वाक्ये वा किं चिन्तयन्ति समासपदं No, not Samaspada. No, which one? Two separate words in a sandhi, right? अस्मत् शब्दस्य मत् वा अस्मत् शब्दस्य मत् वस्तुतः समासः एव समासः अस्मत् अस्मत् निवासः इति अस्मत् इत्युक्ते मम मम निवासः इति प्रातिपदिकद्वयम् अस्मत् निवास इति वयं समासं कुर्मः चेत् अस्मत् इत्यस्मिन् स्थाने मत् इति आगच्छति तथा युष्मद् इति अस्ति किल तव निवासः त्वत् निवासः अथवा त्वन्निवासः इति वदामः so there are rules to shorten these two. But that's not okay. Okay, so that's still pratipadikam, is it? Mat is a pratipadikam, not mat is like a pratipadikam. It becomes pratipadikam in the place of asmad when you do a samasa. Iti niyamah asti. Astu उत्तमम् अग्रे राम महोदय भवान् कृपया भवता उक्तं तन्न रोचते मह्यम् अत्र तत् प्लस् न इति अत्र अस्ति अतः तन् न इति आगच्छति यत् भवता उक्तं तद् मम न रोचते इति तद् मह्यं न रोचते इति अस्ति उत्तमं तत् तद् न अथवा तत् न किमपि भवति सो जष्ट्वे कृते तद् न इति भवति अनुनासिक सन्धौ कृते तन् न इति भवति द्वयमपि सम्यक् उत्तमं धन्यवादः अग्रे अस्तु परमेश्वरन् महोदय भवान् उद्गतानाम् उन्नयनम् अस्माकं कर्तव्यम् उद्गतानाम् उत् नयनं प्रकारः आगच्छति नयनम् अस्माकं कर्तव्यम् एतस्य कः अर्थः ये जनाः दुर्गति प्राप्तवन्तः तेषाम् उन्नयनं करणीयम् इति चिन्तयामि उत्तमम् आं सम्यक् नयनम् इत्युक्ते नयनम् उद्धारणम् उद्धारणं वा अस्तु drawing out coming out of iti bring up anayanam ityukte bring tata unnayanam ityukte lift up iti अस्तु आम् उद्धरणं तदपि सम्यक् एव तथा एव अनुराधा महोदय नवमं संस्कृतवाङ्मयं बहु विस्तृतम् अस्ति संस्कृतवाक्मयं बहु विस्तृतम् अस्ति ककारस्य स्थाने ककारस्य स्थाने ङकारः आदेशः ञकारः आदेशः भवती एव समापयतु कृपया तन्नाम इति पदं
तेन बहुधा प्रयुज्यते। तत् तत् नाम इति पदं तेन बहुधा प्रयुज्यते। तकारस्य स्थाने नकारः आदेशः। तत् नाम तकारस्य स्थाने नकारः आदेशः। वस्तुतः दकारस्य स्थाने तत् नाम becomes तद् नाम ड्यू टू जस्त्वं। तदनन्तरम् अनुनासिकसन्धौ कृते तन्नाम इति भवति। परन्तु अनुनासिकसन्धिः विकल्पितः, अतः वयं तद् नाम इत्यपि वक्तुं शक्नुमः। तद् नाम। अस्तु, अत्र किम् उच्यते? When a classified consonant vargiya vyanjanam is followed by fifth letter of any varga, it is replaced by the fifth letter of respective varga. Astu, this sandhi is optional when it is between two different words. However, when it is between prakriti and pratyaya that begins with anunasika varna, the sandhi is compulsory. Etadeva tatrapi vayam drishtavantah. Vang moolam. Astu, atra vak moolam iti asti. Atra अहं न जानामि कथं, परन्तु मूलम् इति प्रत्ययः अस्ति, न तु पदं। प्रत्ययः अस्ति चेत् वा अस्तु, प्रथमं जस्त्वे कृते वाग्मयम् इति वाग् मूलम् इति भवति, वाग् वाङ् मूलम् इति भवति। तद् मात्रं तन्मात्रम्। अस्तु, मात्रम् is a suffix that begins with anunasika varna makara, so sandhi is compulsory. Astu, apavadah is some kind of exceptional rule, special rule. Astu, yet astu etad sulabam iti chintayami anunasika sandhihi. Idanim agrimam sandhim api pashyamah. Atra bhavantah etadapi पूर्वमेव जानन्ति कुत्र अस्ति। अत्र this is an interesting sandhi. किमर्थम् इति अहं वदामि। पूर्व सवर्ण सन्धिः नाम्ना, फ्रॉम द नेम आदेशः कः भवति इति वक्तुं शक्नुवन्ति वा? पूर्ववर्ण सवर्ण पूर्ववर्णः न पूर्वसवर्ण आमां पूर्ववर्णस्य सवर्णः आदेशः भवति। आम्, तत्र पूर्ववर्णस्य सवर्णः, आम् तत् सत्यमेव। पूर्ववर्णस्य सवर्णः आदेशरूपेण आगच्छति। तन्नाम किम् इत्युक्ते, अस्तु, एतस्य सूत्रमस्ति, एतदपि पश्यामः। किमपि एवम् आगच्छति, चयोः अन्यतरस्यां। एषः सन्धिः अपि विकल्पितः अन्यतरस्याम् इत्युक्ते वा इति, ऑप्शनल इति, इट इज ऑप्शनल इति अर्थः। अत्र उच्यते, किम् उच्यते इति पश्यन्तु। अस्तु, अत्र वयं पश्यामः। अत्र स्पष्टतया लिखितं भवति। एकनिमिषम्। पूर्वसवर्णसन्धिः वस्तुतः बहूनि सूत्राणि सन्ति। वयम् एकमेव प्रसिद्धं सूत्रं पश्यामः इदानीम्। अत्र पश्यन्तु। जयः जयः इति जय इति पूर्वनिमित्तम्, एतस्य सन्धेः पूर्वनिमित्तम् अस्ति। देयर इज नो परनिमित्तं फॉर दिस सूत्र, इट इज अ पूर्वनिमित्तं। पूर्वनिमित्तं किम् इत्युक्ते जय इति पूर्वनिमित्तं। हकारः हकारः स्थानी, जयः हकारः हः अन्यतरस्याम् इति। हकारस्य स्थाने पूर्वसवर्णः आदेशरूपेण आगच्छति इति विकल्पेन।
जै नाम किम् एतदपि वयं जानीमः जै नाम किम् इत्युक्ते अत्र जकारात् आरभ्य अत्र जबगडद जबगडद खप चटत चटत कप इति वर्गप्रथमाः द्वितीयाः तृतीयाः चतुर्थाः ते सर्वे जकारात् आरभ्य पकारपर्यन्तं तथापि यद्यपि अत्र उच्यते तथापि जष्ट्वे कृते एव एषः सन्धिः प्रवर्तते नॉर्मली it is after you do jashtva if the sthani is hakara then this sandhi applies adesha rupena purva savarnah agacchati purva savarnah nama kim iti vastutah savarnah iti इदानीं सवर्णदीर्घसन्धिः वयं पठितवन्तः सवर्णदीर्घसन्धिः नाम a plus a is replaced by the corresponding savarna letter iti tatra a iti savarna letter savarna dirgha sandhi. The word savarna actually has a very specific meaning in vyakarana. Savarna nama, there are many rules that determine what is a savarna. Savarna does not only apply to swaras, it also applies to vyanjanani. Vyanjananam api savarnaha santi. This is very involved, so there's no point going into the details now. Parantu atra there are several rules for determining what is a savarna. Atra pashyanti chete uchcharana sthanam abhyantara prayatnah bahya prayatnah iti. There are three categories of similarities of the various letters depending on the uchcharana sthanam, depending on abhyantara prayatnah. Abhyantara prayatnah nama the parts that are inside the mouth that are used for pronunciation. Bahya prayatnah nama the parts that are outside the mouth that are used for pronunciation. It's very detailed. Etat sarvam avalambya ke varnaha savarnaha iti katyante. So by knowing the uchcharana sthanam, by knowing the abhyantara prayatnah, by knowing the bahya prayatnah, by a combination of all of these, you have to decide which is the closest letter to the other letter. That will be the savarna. Asmin sandarbhe hakaraha asti. So hakarasya पूर्व सवर्णः कः इत्युक्ते वर्ग चतुर्थाः. The varga chaturtaha are the purva savarna of hakara always. Kimartam ityukte ha iti vayam vadamaha. Ha iti vayam vadamaha. Tatra kantaha kantena uchyate apicha some kind of air comes out when you pronounce the hakara. There is some air that is coming out of the mouth. तथा एव वर्ग चतुर्थाः येषां यदि वयं तेषां उच्चारणं कुर्मः तत्समये अपि some kind of air comes out. महाप्राणाः इति उच्यते किल. So gha iti yat vayam vadamaha, there is an explanation of air that is similar to when we pronounce hakara. Is it similar to hakara or gakara, the soft ga? Because it's also the uchcharana sthanam, right? Uchcharana sthanam.
आम् आम् परन्तु उच्चारणस्थानम् इति एव नास्ति यू हैव टू टेक इनटू अकाउंट ऑल ऑफ दीस थ्री all three, right? But आम् ha आम् is अत्र हकारः हकारः are we saying hakaraha and gakaraha are savarnas or gakaraha and ghakaraha are savarnas? we are saying in the kavarga hakaras savarna is ghakara अत्र अस्तु एतद् अहं किञ्चित् चिन्तयित्वा वदामि अत्र अहमपि सम्यक् न स्मरामि परन्तु द परसवर्ण पूर्वसवर्ण प्रश्नः वा No, I mean, ha comes from the stomach and varna chaturtaha api udarat eva agacchati iti aham चिन्तयामि. आम् आम् तथापि वक्तुं शक्नुमः the closest corresponding letter to ha in the gakara in the kavarga or in any of the vargas is the corresponding fourth vargiya chaturtha varna. If it is the purva nimittam is kavargah tarhi kavargasya chaturtha varnah adesha rupena agacchati. If the previous is chavargah tarhi chavargasya jha adesha rupena agacchati. Evam kramena agacchati. अत्र वयं द्रष्टुं शक्नुमः अच् प्लस हलौ अज् झलौ इति प्रथमं किं भवति जस्त्वं जस्त्वे कृते अनन्तरं अत्र एतद् प्रवर्तते पूर्वसवर्णसन्धिः अच् अत्र किम् उदाहरणमासीत् अच् प्लस अस्तु तद्धितम् इति वयं चिनुमः तत् हितं तद्हितम् अस्तु प्रथमं तत् हितम् इति भवति तद् हितं जष्ट्वे कृते तदनन्तरं किं तद् हितं पूर्वसवर्ण एवं तद्धितम् इति रूपं सिद्ध्यति वयम् एतत् जानीमः प्रायः तद्धितम् इति तद्धितप्रत्ययाः इति वयं जानीमः तत्र तद् हितं तद् धितम् इति हकारस्य स्थाने धकारः आदेशरूपेण आगच्छति तद्धितम् इति इदानीं कांश्चन अभ्यासान् कुर्मः अथवा उदाहरणानि पश्यामः भाग्या महोदय भवती एव आरम्भं करोतु कृपया वणिक् सति हकारस्य स्थाने घकारः आदेशः भवति वणिक् सति उत्तमं धन्यवादः शारदा महोदय अग्रिमम् ह्रासः ह्रासः मकारस्य स्थाने तस्य चतुर्थवर्णः आदेशः भवति इदानीं न हकारस्य स्थाने मकारस्य चतुर्थवर्णः आदेशः भवति अभ्रासः उत्तमं ह्रासः इत्युक्ते किं महोदय शार्टेज अत्र वाटर शॉर्टेज ओके अप इज up so up has become up and then it goes सत्यं वाटर शॉर्टेज इति अप् इत्यस्य ह्रासः उत्तमं राम महोदय भवान् अग्रिमम्
जगद् प्लस हिताय जगद्धिताय इति दकारस्य चतुर्थ वर्णः अस्ति ध इति, अतः जगद्धिताय। अस्तु, उत्तमं, धन्यवादः। अनुराधा महोदय, भवती अग्रिमं करोति वा कृपया? पदत् हिमं पदत् धीमं दकारस्य स्थाने दकारः आगच्छति। उत्तमं, धन्यवादः। द स्नोफाल् इति वक्तुं शक्नुमः। अस्तु, नरेश महोदय। सम्राट् हसति। हकारः स्थाने डकारस्य सवर्ण चतुर्थः आगत, सम्राट् हस्ति। उत्तमं। सूर्य महोदय। सुहृत् पृष्ठः हकारस्य स्थाने थ वर्गस्य चतुर्थ वर्ण दकारः सुहृत् पृष्ठः। उत्तमं, धन्यवादः। परमेश्वरन् महोदय। हर्म्याणि हकारस्य चतुर्थः वर्णः हकारः। षड्धर्म्याणि। अतः हर्म्याणि नाम किं? तस्य कः अर्थः? हर्म्य नाम किं? प्रासादः वा? अस्तु, उत्तमम्। एवम्, अस्तु, नरेश महोदय, भवान् समापयतु कृपया। वाग् योगहीनः। अत्र हकारः स्थाने गकारस्य चतुर्थवर्ण घकारः वाग्हीनः। धावद् योगहरिणः। अत्रापि हकारस्य स्थाने दकारस्य चतुर्थवर्ण ध आगत, धावद्धरिणः। तद् योग हि हकारस्य स्थाने दकारस्य चतुर्थवर्ण ध आगत, तद्धि। उत्तमं, धन्यवादः। अत्र पश्यन्तु, परीक्षायां प्रायः ते वाक् प्लस् हीनः इति ददति चेत् अपि भवन्तः जानन्ति इदानीं वाक् इति प्रथमं जष्ट्वं करणीयं। तद् जष्ट्वे कृते वाग् इति आगच्छति। तदनन्तरं अत्र पूर्वसवर्णसन्धिः क्रियते, वाग्हीनः इति रूपम् आगच्छति इति। अस्तु, अस्तु, एतेन वयं सन्धिपठनम् अद्य समापयामः। इदानीम् एका प्रहेलिका अस्ति, तां प्रहेलिकां कुर्मः। अस्तु, किञ्चित् अहं लघु करोमि। इदानीं कः वा का पठितुम् इच्छति प्रहेलिकाम्? अहं पठामि। अस्तु, शारदा महोदय, पठतु। अपूर्वः अयं मया दृष्टः कान्तः कमललोचने शो अन्तरं यः जानाति सः विद्वान् न अत्र संशयः। अस्तु, वस्तुतः पदच्छेदं कृत्वा अत्र लिखितमस्ति। अस्तु, चिन्ता नास्ति।
अस्तु अहमपि एकवारं पठामि अपूर्वः अयं मया दृष्टः कान्तः कमललोचने शोऽन्तरं शो अन्तरं यः विजानाति सः विद्वान् न अत्र संशयः इति। अस्तु इदानीं शारदा महोदय एतस्य अन्वयं कर्तुं प्रयत्नं करोति वा? शो अन्तरं शः इस् शः if it is so पूर्वरूपं आं सत्यं तदेव अहम् उक्तवान् अत्र सन्धिविच्छेदं कृत्वा लिखितमस्ति आफ्टर् द सन्धि स्प्लिट् अपूर्वः कमललोचने मया अयम् अपूर्वः कान्तः दृष्टः। एकनिमिषम् अपूर्वः अकारः पूर्वः अस्ति ककारः अन्तः अस्ति सकारः मध्ये अस्ति। अस्तु एकनिमिषम् अत्र वाक्यद्वयम् इति स्वीकुर्मः वाक्य अस्तु किं छेदं कृत्वा अत्र प्रथमं वाक्यम् एव वयं प्रथमं पश्यामः अपूर्वः अयं मया दृष्टः कान्तः कमललोचने इति एकं वाक्यम् एतस्य प्रथमम् अन्वयं कुर्मः तदनन्तरं द्वितीयस्य वाक्यस्य कुर्मः अस्तु अत्र अत्र क्रियापदं किम् दृष्टः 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 अस्ति इति दृष्टः अस्तु इदानीं क्रमशः गच्छामः कः दृष्टः कः दृष्टः प्रथमा विभक्ति रूपाणि प्रथमं वयं पश्यामः अथवा कीदृशः दृष्टः तथा दृष्टः इति प्रथमा विभक्त्याम् अस्ति तस्य विशेषणानि कानि अयम् अपूर्वः कान्तः दृष्टः अस्ति इदानीं द्वितीया विभक्त्यां किमपि नास्ति तृतीया विभक्त्यां किमपि अस्ति वा तस्य प्रश्नः कः केन दृष्टः केन दृष्टः उत्तमं धन्यवादः शारदा महोदय केन दृष्टः मया दृष्टः मया दृष्टः अतः मया अयम् अपूर्वः कान्तः दृष्टः अस्ति कमललोचने इति कमललोचने संबोधनं पृथक् वाक्यं हे कमललोचने हे कमललोचने कमललोचना इत्यस्य कमललोचने इति संबोधनं हे कमललोचने मया अयम् अपूर्वः कान्तः दृष्टः इति एकं वाक्यम् अस्तु शोऽन्तरं शो अन्तरं यः विजानाति सः विद्वान् नात्र संशयः अस्तु क्रियापदं विजानाति नास्ति अत्र वस्तुतः क्रियाद्वयम् अस्ति नास्ति
अपि च विजानाति। प्रथमं वयं विजानाति इत्यस्य अन्वयं कुर्मः। अत्र किं विजानाति यः विजानाति यः विजानाति सः विद्वान् अस्ति इति। यः विजानाति सः विद्वान् अस्ति इति एकं वाक्यभागम् एकं भागम् अस्ति। तदनन्तरम् अत्र नास्ति इत्यस्य क्रियापदस्य वाक्यं किम्? संशयः अत्र संशयः नास्ति अत्र संशयः नास्ति। अत्र संशयः नास्ति। अपि च अत्र अवशिष्टमस्ति शो अन्तरम् इति। तत् कुत्र अन्वितं? Where, in what sentence will it fit in? शो अन्तरं यः अत्र एव इति चिन्तयामि। स्वीकरणीयं। शो इति पूर्वं स्वीकरणीयम्। एवं वा? शो इत्युक्ते किं महोदय? पूर्णवर्ण एव। यः शो अन्तरं विजानाति सः विद्वान्। आम् आम्। Show means what? I didn't get it. Show means अस्तु तदेव सा एव प्रहेलिका। that is the mystery of the preheli, part of the mystery. What is the meaning of show इति? अन्तरम् इति वयं जानीमः। अन्तरं नाम in between, inside, inside. शोऽन्तरम्। अस्तु, इदानीम् एतस्य अन्वयं कृतवन्तः। तस्य सम्पूर्णम् अर्थं किम् इति अर्थः कः इति पश्यामः। हे कमललोचने, मया अयम् अपूर्वः कान्तः दृष्टः अस्ति, यः शो अन्तरं विजानाति सः विद्वान् अस्ति इति अत्र संशयः नास्ति। एवं वक्तव्यम्। अवगच्छन्ति वा? अत्र हे कमललोचने, मया अयम् अपूर्वः कान्तः दृष्टः, यः शो अन्तरं विजानाति सः विद्वान् अस्ति इति अत्र संशयः नास्ति। अस्तु, इदानीम् अपूर्वः कान्तः दृष्टः। अपूर्वः नाम किं? तस्य कः अर्थः? अपूर्वः, अद्भुतः, रेर् अथवा विरलः अथवा नोवेल् इति, किमपि न्यू इति, तथा कान्तः। So this means actually this word, these sentences mean the Kamala Lochane, the person who is knowing what is inside you is a Vidwan. Is it that? No. Kamala Lochane is just a filler. It is just making of some words. Just एकां महिलां दृष्ट्वा किमपि वदति इति चिन्तयतु। तस्याः महिलायाः लोचने कमलम् इव अस्ति इति चिन्तयतु। कमलम् इव स्तः, अतः कमललोचना इति तस्य नाम इति। कस्यापि महिलायाः नाम कमललोचना इति चिन्तयतु। एकः पुरुषः तां वदति एवं, हे महिले, हे कमललोचने इति चिन्तयतु। मया अयम् अपूर्वः कान्तः दृष्टः। अयम् इत्युक्ते एषः अपूर्वः अद्भुतः किमपि कान्तः दृष्टः। कान्तः नाम किम्? Radiance, something like that. सत्यं। आम्, वस्तुतः कान्तः नाम लवर् इति
चिन्तयितुं शक्नुमः इदानीं श्रीकान्तः श्री इत्यस्याः कान्तः इति परन्तु अत्र कान्तः नाम सुन्दरः किमपि ब्यूटिफुल् रेडियंट किमपि तथापि अर्थः अस्ति सो by me is seen this new beautiful thing iti यः शो अंतरं विजानाति सः विद्वान् इति अत्र संशयः नास्ति whoever knows about this show antaram the sha in the in between सः विद्वान् इति संशयः नास्ति इति सः वदति एषा प्रहेलिका अस्ति तस्य एकम् उत्तरम् अस्ति तदेव वयं इदानीम् ऊहां कुर्याम शो अंतरम नाम शो इत्युक्ते शकारः इति चिन्तयतु शकारः इति चिन्तयतु only drishtaha but drishtaha has shakara not shakara This Prahelika, only the writer can find the what was inside him. Satyam. Sha is inside it. Shakara is inside. Shaha antaram. उत्तरं दत्तमस्ति खलु आ पूर्वः अकारः पूर्वः का अन्तः अशोका इति उत्तरमस्ति आकाशः is it अशोकः अत्र वस्तुतः अपूर्वः इत्युक्ते अकारः पूर्व ओके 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 अपूर्वः अपूर्वः शो अंतरम अन्तः शो मध्ये अंतरम शोक शो अंतरम अस्तु शो अंतरम का अन्तः का अन्तः इत्युक्ते ककारः अन्ते यस्य अस्ति अशोकः इति वस्तुतः सः प्रायः एकं सुन्दरं वृक्षम् अशोकवृक्षं पश्यति एवं वदति अशोकः अस्तु उत्तमम् एतेन वयम् अद्यतनवर्गं समापयामः इतोपि अहं चिन्तयामि विसर्गसन्धि द्वयमेव अवशिष्यते इति चिन्तयामि तद् वयम् अग्रिमकक्षायां समाप्य किञ्चित् नूतनं किमपि पाठं पठामः अस्तु अहं मङ्गलश्लोकं वदामि तदनन्तरं प्रश्नाः सन्ति चेत् कृपया पृच्छन्तु ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ओम शांति शांति शांतिः हरिः ओम श्री गुरुभ्यो नमः हरिः ओम अस्तु सर्वेभ्यो धन्यवादाः धन्यवादः शुभदिनं शुभरात्रिः च पुनर्मिलामः